नमः सर्वेभ्यः। अद्य दशगणी प्रक्रियायाम् 18 पाठः आशीर्लिङ्ग् लकारस्य रूपाणि कथं भवन्ति इति अद्य पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। आर्धधातुकलकारेषु त्रयः लकाराः अस्माभिः अधीताः। तत्र प्रथमः लृट् लकारः सामान्य भविष्यत्कालार्थे उपयुज्यते। लृट् लकारस्य स्यतासील् लृटोः इत्यनेन लृट् लकारे परे धातोः स्य इति विकरणप्रत्ययः क्रियते। सर्वेभ्यः धातुभ्यः लृट् लकारे परे स्य विकरणः भवति। प्रत्ययाः यथा लट् लकारे तथैव भवन्ति। स्य विकरणः अदन्तमस्ति, अतः अदन्ताङ्गेभ्यः लट् लकारस्य प्रत्ययाः यथा भवन्ति तथैव लृट् लकारे भवन्ति। अपि च यदि धातुः सेट् अस्ति तर्हि स्य इति आर्धधातुकप्रत्ययः वलादि आर्धधातुकप्रत्ययः, अतः तस्य इडागमः भवति। आर्धधातुकस्य वलादेः इति इ स्य इडागमे कृते इणः परत्वात् इण्कोः इति अधिकारे आदेशप्रत्यययोः इत्यनेन षत्वमपि भवति। धातुः प्रत्ययः इदानीं धातुः स्यति स्यतः स्यन्ति अथवा इष्यति इष्यतः इष्यन्ति इति प्रत्ययः। धातुः यदि इगन्तः अस्ति अथवा लघु इगुपधः अस्ति तत्र सार्वधातुकार्धधातुकयोः इति पुगन्तलघुपधस्य च इति वा गुणः भवति। अन्य सन्धिकार्याणि यथासम्भवं भवन्ति। यथा अद् स्यति इति स्थिते खरिच इत्यनेन चर्त्वं भवति। प्रायेण चर्त्वमेव सकारः खर्वर्णः इत्यतः यत्र यत्र शक्यते तत्र खरिच इत्यनेन चर्त्वं भवति। गुणे कृते कदाचित् आदेशप्रत्यययोः इत्यनेन षत्वमपि भवेत् इति लृट् लकारस्य सामान्यं ज्ञानम्। लृङ् लकारः हेतुहेतुमद्भावे भूतकाले अथवा भविष्यत्काले क्रियातिपत्तौ गम्यमानायां भवति। So all three are required to use लृङ्. So hetu hetumadbhava, atah kriyadvayam bhavedeva. So there is a karana and there is a karya. That is the first. Second, kala, it can be bhuta or bhavishyat. Kriyayaha atipattihi अनिष्पत्तिः क्रिया न भवति इत्यर्थे एव प्रयोगः लृङ् लकारस्य भवति। प्रक्रियादृष्ट्या तु अत्रापि स्यतासील् लृटोः इत्यनेन स्य विकरणः। स्य प्रत्ययः अदन्त अङ्गेभ्यः लङ् लकारस्य प्रत्ययाः यथा तथैव लृङ् लकारे अपि भवन्ति। तस्थस्थमिपां तां तं तामः नित्यङ्गितः इतश्च इति। पुनः स्य इत्यस्य इडागमः यदि धातुः सेट् अस्ति तर्हि प्रत्ययस्य इडागमः भवति। अत्र केनचित् पृष्टं सर्वदा अपि इडागमः प्रत्ययस्य एव भागः। अतः यदि यथा एध धातुः अस्ति एधि स्य एधिष्य इत्यस्ति तत्र यदि सो यु हाव् एध इति धातुः मध्ये इडागमः अस्ति इ स्य। अत्र इडागमः सर्वदा प्रत्ययस्य एव अवयवः। यः आगमः इट् इति आगमः आद्यन्तौ टकितौ इत्यनेन टित् कितौ यस्य उक्तौ तस्य क्रमात् आद्यन्त अवयवौ स्तः। टित् अतः स्य प्रत्ययस्य एव आद्यवयवः। अतः एध् इति अङ्गम् इस्य इति प्रत्ययः। किमर्थमुच्यते? यदि एधि इति स्वीक्रियते, यदि धातोः भागः इति स्वीक्रियते तदा सार्वधातुकार्धधातुकयोः इत्यनेन गुणस्य प्रसक्तिः भवति।
एधे इति भवेत् तत्तु नास्ति इडागमः सर्वदा प्रत्ययस्य एव भागः यथा इदानीं दशमगणं पश्यामः तत्र चोरी इति धातुः अनन्तरं पुनः तत्र इडागमः अस्ति ईस्य इति प्रत्ययः अत्र प्रत्यये परे इगन्तत्वात् अत्र गुणः भवति चोरे इस्य चोरयिष्य इति भवति किन्तु अत्र एधि इत्यत्र एधे इति न भवति किमर्थं तत्र इकारः प्रत्ययस्यैव अवयवः न तु धातोः तत् सर्वदा स्मर्तव्यं कदाचित् भ्रमः भवति इडागमः सर्वदा प्रत्ययस्य एव भागः धातुं दृष्ट्वा गुणः कर्तव्यः धातुः इगन्तः अस्ति चेत् अथवा धातौ उपधायां लघु इक्वर्णः अस्ति चेत् गुणः भवति सन्धिकार्याणि अपि अत्र यथायोग्यं भवन्ति तृतीयः लकारः लुट् लकारः अनद्यतन भविष्यत्कालार्थं बोधयति स्यतासीन् लृलुटोः इत्यनेन तत्र तास् इति विकरणः भवति तास् यदा भवति तत्र अङ्गम् अनदन्तं भवति धातुः प्लस् तास् इस् द अङ्ग फॉर द तिङ् प्रत्यय तिङ् प्रत्ययस्य अङ्गम् अनदन्तम् अस्ति अतः अनदन्त अङ्गेभ्यः लट् लकारस्य यथा प्रत्ययाः तथा भवन्ति तास् इत्यपि वलादि आर्धधातुक प्रत्ययः अस्ति अतः आर्धधातुकस्य वलादेः इत्यनेन धातुः सेट् अस्ति चेत् इडागमः भवति पुनश्च अत्र तिङ् प्रत्ययस्य आदेशाः सन्ति लुटः प्रथमस्य डारौ रसः इत्यनेन परस्मैपदे आत्मनेपदे उभयत्रापि प्रथमपुरुषप्रत्ययानां डारौ रस् इति आदेशाः भवन्ति अत्र डा प्रत्ययस्य विषये विशेषः ज्ञातः अनेकाल्त्वात् सः सर्वादेशः भवति आदेशे कृते तस्य प्रत्ययत्वं स्थानिवद्भावेन प्रत्ययत्वं भवति प्रत्ययत्वात् डकारस्य एकं क्षणं क्षम्यताम् तत्र डा इति आदौ तस्य प्रत्ययत्वं नास्ति प्रत्ययाधिकारात् बहिः आदेशः दत्तः अतः अनेकाल्त्वात् सर्वादेशः क्रियते सर्वादेशे कृते स्थानिवद्भावेन तस्य प्रत्ययत्वम् आपद्यते ततः चुटु इत्यनेन डकारस्य इत्संज्ञा भवति ततः तास् प्रत्ययस्य अपि आदेशाः दृष्टाः अस्माभिः टेः इत्यनेन टि लोपः डा इत्यस्मिन् परे डित्व सामर्थ्यात् अभस्यापि टेर् लोपः इत्यतः तास् प्रत्यये आस् इति भागस्य लोपः भवति त आ ता इति प्रत्ययः तासस्त्योर्लोपः इत्यनेन सकारादौ प्रत्यये परे लोपः यत्र टेः इति विशिष्य न निर्दिश्यते तत्र लोपः अलोन्त्यस्य इत्यनेन केवलम् अन्त्यस्य सकारस्य भवति अतः तास् सि तासः सकारस्य लोपे तासि तासे इति भवति रेफादौ प्रत्यये परे रीच इत्यनेन लोपः तास् रौ becomes तारौ तास् रः becomes तारः ह एति एकारादौ प्रत्यये परे तास् प्रत्ययस्य हकारादेशः अयमपि अलोन्त्यस्य इत्यनेन अन्त्यादेशः सो ताः ए ताहे एधिताहे इति धि च इत्यनेन धकारे परे सकारस्य लोपः भवति सो तास् द्वे becomes ताद्वे प्रत्यय त्रयेण अन्त्यलोपः क्षम्यतां सूत्रत्रयेण अन्त्यलोपः एकेन टिलोपः अपरेण हकारादेशः विधीयते केऽपि प्रश्नाः एनी क्वेश्चन्स और डाउट्स in the prakriya for lut lakara yes priya bhagini halicha that sutra where it should be applied actually in which stage of the prakriya at the end ideally at the end because it is a tripadi because halicha dirghaha when followed by a hal yes hal
for div dhatu, initially we have G pratyaya. Means that is also a hal, right? Yeah, that is hal, but it is a tripadhikarya, right? So it is all That's asiddha. what. So in that stage we won't get the dirgha first No. itself. Yes, we No. won't get dirgha. So it has to be done at the And end, one more and doubt. we get that only in anit pratyaya. We see one was shyan, where it is yakara. See, div, siv, both those dhatus are set dhatus. So if there is a valadi, valadi means any vyanjana other than yakara, right? So any other pratyaya, they are set dhatus, so immediately there will be idagama. So divadhatu and sivadhatu will not come across a hal directly in ardha dhatukas. Okay. If it is a sarva dhatuka, then automatically you get shyan. When you have shyan, halicha ityanena dirghaha bhavati. Or we will see today in Ashirling Lakara, there is a Yakaradi Pratyaya. There only we get Halicha. In all other cases, Halicha will not apply. Because if the Pratyaya is Ardha Dhatuka, it will either be Ajadi or it will be, if it is Valadi, immediately you will get Idagama. So it will again become Ajadi. The only possibility of applying Halicha is when the Pratyaya is Yakaradi. Okay. And one more doubt. In Jashas tatodhodhaha, that takara and thakara, in which form it must be? That is, in ti we get and ta we get, but everywhere. Anywhere it is when just it is takara. tas, no, when it is tas also, that takara will it get? Yes, it will. It will. Oh, Wherever it is, will. just takara or takara. That is why we saw rudh plus ta. It becomes rodha. So rudh dhatu, if we look at the prakriya for rudh in lutlakara, so you get rudh. The pratyaya is, let us assume it is like, say you get rudh and ti. Ti is replaced by rudh tas ti. And rudh tas a. Lura prathamasya darau rasaha. Then you get rudh t a. This is by tehe tilopa. Then you get the guna rodh ta. This is by puganta laghupadhasya cha. Now you have jhash, and following jhash you have takara. So it is rodh dha. So jhashas tathor dhodha. Okay. Then rodh dha. Jhalam jhashi. So you get rodha, rodharo, rodharaha. Jhashastathor dhodha is basically a sandhi. It is only two letters which are being involved. One is a jhash letter here, the other is a takara here. So it doesn't care whether it is pratyaya or anything. Like you would apply, even if you just have a plus a, we can apply savarna dirgha. Here also, if you have a jhash letter and a takara, you will get jhashastathor dhodha. Okay. Except of course if it is a nishedha. Any other questions? Yeah. No, thank you. One moment, please. Okay. So, Lutlakarasya Pratyayaha. This is just a recap what we saw. So, Lutah Prathamasya Da, Rau, Raha in both. Then you have Tehe for the Da, Richa for Rau and Ras, Tasastyor Lopaha for C and Se, Hayeti for A, and Dhicha for Dve. Okay. So we will move on to the 8th lakara, which is the Ashirling lakara. So Ashishi ling lotau iti sutram asti. Sutram purvam api drishtam lot lakarasya vishaye. So Ashirarthe ling lakaraha lot lakaraha bhavati. So Ashihi is apraptasya prapticha Ashihi ityuchyate. Tatra ling lakaraha bhavati tasya Ashirling iti nama kriyate. कः भेदः उभयत्रापि वस्तुतः लिङ् इत्येव लकारः तर्हि विधिलिङ् लकारात् आशीर्लिङ् लकारः कथं भिद्यते इति पश्यामः चेत्
प्रथमम् अस्ति लिङ्गाशिषि इति सूत्रेण आशीर्लिङ् लकारस्य आर्धधातुकसंज्ञा अस्ति। विधिलिङ् लकारः सामान्यतः तिङ्क्षित् सार्वधातुकम् इत्यनेन सार्वधातुकसंज्ञां प्राप्नोति। लकारः न, लकारस्य स्थाने तिप् तिबादिप्रत्ययाः, किन्तु अत्र साक्षात् लकारस्यैव आर्धधातुकत्वं विधीयते। अतः लकारस्य स्थाने ये प्रत्ययाः तिप्तस् झि इत्यादि तेषामपि आर्धधातुकत्वमेव अस्ति, सार्वधातुकत्वं नास्ति इति प्रथमः भेदः। द्वितीयं किदाशिषि इति सूत्रमस्ति। यासुट् परस्मैपदेषु उदात्तोङिच्च कित् आशिषि इति सूत्रक्रमः। परस्मैपदे लिङ्लकारस्य प्रत्ययानां यासुट् इति आगमः विहितः, स च ङित् विहितः। यासुट् परस्मैपदेषु उदात्तः ङिच् इति। अनेन सूत्रेण आशीर्लिङ्लकारे यः यासुट् क्रियते सः कित् भवति इत्युच्यते। अत्रापि सर्वेषां प्रत्ययानां यासुट् इत्येव आगमः भवति, सः कित् भवति इत्युच्यते। ङित्वा कित्वा कः भेदः? सामान्यतः इत्युक्ते ङिति च इति गुणनिषेधे कर्तव्ये भेदः नास्ति। कित् चेदपि गुणनिषेधः भवति, ङित् चेदपि गुणनिषेधः भवति। तर्हि कित्वस्य विशेषविधानस्य प्रयोजनं कुत्र दृश्यते इति चेत् तत्र विशिष्टधातवः सन्ति, येषां कित् प्रत्यये परे सम्प्रसारणं विधीयते। वचि स्वपि यजादीनां किति इति सूत्रमस्ति। तेषां धातूनां वचधातुः, स्वपधातुः, यजादि धातवः तेषां कित् प्रत्यये परे सम्प्रसारणं भवति। सम्प्रसारणम् इग् यणः सम्प्रसारणम्। यणः स्थाने यः इक् वर्णः भवति तस्य सम्प्रसारणम् इति संज्ञा भवति। तत् सम्प्रसारणं कित् चेद् एव भवति, ङित् चेत् न भवति। अत एव इदानीं स्वप् धातुं स्वीकुर्मः चेत् तत्र वस्तुतः अत्र साक्षात् न ज्ञायते, यतोहि मध्ये अत्र विकरणप्रत्ययः अस्ति, किन्तु अत्र सुप्यात् इति आशीर्लिङ् लकारः यत्र क्रियते तत्र स्वप् इति धातुः, किन्तु वकारस्य उकारः सम्प्रसारणं भवति। कित् चेद् एव भवति। यदि आशीर्लिङ् लकारे यासुट् विहितः सः अपि ङित् अभविष्यत् तर्हि अत्र सम्प्रसारणं न भविष्यत्। So if the yasut for ashirling was also ङित्, there would not have been a samprasarana here, because that samprasarana is only kiti. Vachisvapi yajadinam kiti. So yajadhatuh api asti. Yajet ijjat iti yakarasya ikaraha samprasaranam bhavati ashirling lakare. So that is because the yasut there is kit. Okay. So अन्यत्र सामान्य धातुषु तस्य कित्वस्य विशिष्य प्रयोजनं न ज्ञायते, अस्माभिः अधीयमानेषु धातुषु न ज्ञायते, किन्तु स्मर्तव्यम् आशीर्लिङ् लकारे सः यासुडागमः कित् भवति इति स्मर्तव्यम्। प्रक्रियादृष्ट्या मुख्यः अपरः भेदः पूर्वमुक्तं लिङ्गाशिषि इत्यनेन आशीर्लिङ् लकारः आर्धधातुकः, अतः लिङ्गः सलोपो अनन्त्यस्य इति विहितः सलोपः न भवति आशीर्लिङ् लकारे। सः लोपः सार्वधातुके लिङि एव। सार्वधातुकलिङ् लकारः चेत् लिङ् तस्य सकारस्य लोपः भवति, आर्धधातुकलिङि सलोपः न भवति। सलोपः न भवति इत्युक्ते लिङ्गः सलोपो अनन्त्यस्य इत्यनेन सलोपः न भवति, किन्तु अत्रापि सलोपः कदाचित् भवति। तत्र किं निमित्तम् इति चेत् स्कोः संयोगाद्योः अन्ते च इति सूत्रमस्ति। संयोगान्तस्य लोपः इति सामान्यं सूत्रं कदाचित् श्रुतं स्यात्। सामान्यतः संयोगान्तं यत् पदं तत्र अन्त्यवर्णस्य लोपः भवति। Usually if there is a pada ending in a sanyoga, the last letter of the sanyoga will be deleted. Okay, so this is an apavada to sanyoganta lopa. I am sanyogadi lopaha.
संयोगस्य आदौ सकारः ककारो वा अस्ति चेत् सो संयोगः कः हलो अनन्तराः संयोगः द्वयोः हल्वर्णयोः मध्ये अज्वर्णः नास्ति चेत् अज्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः अतः तयोः द्वयोः वर्णयोः संयोगः इति संज्ञा भवति तत्र संयोगे प्रथमः वर्णः सकारः ककारो वा अस्ति चेत् अपि च तदनन्तरं संयोगानन्तरं झल्वर्णः अस्ति चेत् अथवा संयोगः पदान्ते अस्ति चेत् सकार ककारयोः लोपः भवति इत्युच्यते तत्र उदाहरणं पश्यामः चेत् ज्ञायते यास् त् अस्माकं किमस्ति प्रत्ययः तिप् प्रत्ययः तत्र इतश्च इत्यनेन इकारस्य लोपे यास् त् एकं क्षणं वस्तुतः अत्र सकारद्वयमस्ति यासुटः एकः सकारः अस्ति लिङ्गस्युट् यासुट् परस्मैपदेषु उदात्तोङिच्च किदाशिशि इत्यनेन यासुट् आगमः विहितः तस्य एकः सकारः अस्ति तदनन्तरं सुट् तिथोः इत्यनेन एकः सकारः विहितः अस्ति तदनन्तरं तकारः अस्ति इदानीम् अत्र स त् इति संयोगं स्वीकुर्मः स त् इति संयोगः संयोगस्य आदौ सकारः अस्ति संयोगस्य आदौ सकारः अस्ति स च संयोगः पदान्ते अस्ति सो फर्स्ट लेट अस टेक दिस संयोग सो सकार तकारयोः संयोगः संयोगस्य आदौ सकारः अस्ति स च संयोगः पदान्ते अस्ति अतः अस्य सकारस्य लोपः भवति so you can delete the sakara then you still have another sanyoga now sakare lupte asya sakarasya takarasya cha sanyogah asti atrapi padantatvam asti atah asyapi sakarasya lopah bhavati so padante sanyogah asti tatra prathama varnah sakarah chet तस्य सकारस्य लोपः भवति स्कोस् संयोगाद्योरन्ते च इत्यनेन पुनः अत्र पश्यामः ताम् तस् प्रत्ययः तस्य ताम् आदेशः अत्रापि यासुटः सकारः अस्ति सुटः सकारः अस्ति now if we look here so there is a sanyoga of s and t here right अत्र सकार तकारयोः संयोगः अस्ति किन्तु अग्रे किमस्ति आकारः अस्ति this is not at padanta and अग्रे आकारः अस्ति अतः अस्य सकारस्य लोपः न भवति एतं संयोगं स्वीकुर्मः चेत् सकारद्वयस्य संयोगः तत्र संयोगस्य आदौ सकारः अस्ति अग्रे तकारः अस्ति तकारः झल् अतः अस्य सकारस्य एव लोपः भवति यासुटः सकारस्य लोपः भवति सुटः सकारः तिष्ठति अतः यास्तां भूयात् भूयास्तां भूयासुः इति रूपं सो यास्ताम् इत्यत्र यासुटः सकारस्य झलि परे अग्रे तकारः अस्ति कुत्र तकारः संयोगानन्तरं यः वर्णः सः द्रष्टव्यः स इति संयोगः अग्रे झल् वर्णः अस्ति अतः संयोगादेः सकारस्य लोपः सो यु गेट् या फ्रॉम यासुट् स फ्रॉम सुट् and त from प्रत्यय यास्ताम् अत्र तु पदान्ते अस्ति इत्यतः उभयोः सकारयोः लोपः भवति सूत्रमस्ति स्कोस् संयोगाद्योरन्ते च स्पष्टम् इदं सूत्रं बहु मुख्यम् आशीर्लिङ्ग् लकारस्य प्रक्रियायाम् Bhagini, could you please explain the first yas is the once again, Bhagini? Yeah. So यास् स् त् अस्ति अत्र एतं संयोगं स्वीकुर्मः सकार तकारयोः संयोगः अस्ति राइट सकार तकारयोः संयोगः पदान्ते अस्ति संयोगस्य आदौ सकारः अस्ति
अतः स्को संयोगाद्योरन्ते च इत्यनेन सकारस्य लोपः भवति। लोपे कृते किमस्ति? या स् यासुटः सकारः अस्ति, अनन्तरं तिपः तकारः अस्ति। सुटः सकारः लुप्तः, यासुटः सकारः अस्ति, तिप् प्रत्ययस्य सकारः अस्ति। इदानीं तत्र पुनः संयोगः अस्ति। स् त् अयं संयोगः अपि पदान्ते अस्ति। पदान्ते संयोगस्य आदौ सकारः अस्ति, अतः तस्यापि तेनैव सूत्रेण स्को संयोगाद्योरन्ते च इत्यनेनैव सूत्रेण लोपः भवति। अतः यात् इत्येव शिष्यते। Okay. So यास्ताम् इत्यत्र पदान्ते नास्ति, झल् परकत्वम् अस्ति. So there are two nimittas where ko sanyogadyorante cha happens. One is that the sanyoga should be padanta, not the sakara. Sakara will not be padanta because sakara is at the beginning of a sanyoga. There will definitely be a letter after sakara. So padante sakarasya lopah na bhavati. Upadhayam, basically if the upadha has sakara and it is a pada, then padante sko sanyogadyorante cha ityanena lopah bhavati. So padanta is one nimitta for sko sanyogadyorante cha. The other nimitta is jhali pare, if the sanyoga is followed by jhal. So what do we have here? We have s, yasutaha sakaraha, sutaha sakaraha, tadanantaram takaraha. So takara is jhal, and you have a sanyoga of two sakaras. The first sakara of that sanyoga is deleted, jhali pare. Jhali pare sanyogadehe sakarasya lopaha. The second sakara will remain because there is a sanyoga here, but following the sanyoga there is no jhal, there is akara. So the second sakara cannot be deleted, only the first sakara can be deleted. Clear? So इदानीम् आशीर्लिङ्ग् लकारे प्रत्ययनिर्माणं कथं भवति इति पश्यामः. It is very similar to विधिलिङ्ग्. So आदौ किं क्रियते? लङ् लकारस्य प्रत्ययाः तस्थस्थमिपां तां तं त अमः नित्यं ङितः इति सकारलोपः इतश्च इति इकारस्य लोपः. So that is लङ् लकार the same. तेन सह लिङ् लकारस्य विशिष्य आदेशत्रयं विहितमस्ति. झेर् जुस् इत्यनेन झि प्रत्ययस्य जुस् आदेशः भवति. इटः अत् इत्यनेन इट् प्रत्ययस्य अ आदेशः भवति. झस्य रन् इति रन् आदेशः. एते त्रयः आदेशाः लिङ् लकारस्य विहिताः. विधिलिङ् लकारे अपि भवन्ति, आशीर्लिङ् लकारे अपि भवन्ति. So त ताम उस् स तम त अम वम त आताम रन् था सा थाम ध्वम अवहि महि इति प्रत्ययाः. So that is the first step. तदनन्तरं किं क्रियते? आगमः. परस्मैपदेषु यासुट् आगमः, आत्मनेपदेषु सीयुट् आगमः सर्वेषां प्रत्ययानां भवति. So यथा विधिलिङ्ग् लकारे अत्रापि यासुडागमः सीयुडागमः उभयं भवति, सर्वेषामपि प्रत्ययानां भवति. तदनन्तरं सुट् तीथोः यत्र तकारः थकारो वा अस्ति, so तकारात् पूर्वं सकारागमः. So यास् स ताम्, यास् स तम्, यास् स त, सीय स त, सीय आस् ताम्. सर्वत्रापि तकारस्य आदौ थकारस्य आदौ सुट् आगमः भवति. So these three steps are common to विधिलिङ्ग् and आशीर्लिङ्ग्. प्रत्यय आदेशाः लङ् लकारस्य आदेशाः, लिङ् लकारस्य विशिष्टाः आदेशाः. तदनन्तरं यासुट् अथवा सीयुडागमः, तदनन्तरं सुडागमः समानं भवति. The next step is the lopa. विधिलिङ्ग् लकारे किं कृतं? लिङ्गस्य लोपो अनन्त्यस्य इति सर्वेषां सकाराणां लोपः कृतः. So both yasut and sut and siyut, सर्वेषाम् आगमानां सकाराः लुप्ताः विधिलिङ्ग् लकारे. अत्र तथा लोपः न भवति. निमित्तं दृष्ट्वा लोपः कर्तव्यः.
पदान्ते अथवा झलिपरे पदान्तत्वं वस्तुतः अत्रैव भवति तिप् प्रत्यये अन्यत्र कुत्रापि पदान्तत्वम् अत्रापि अस्ति तिप् सिप् उभयोः स्थलयोः पदान्ते संयोगः अस्ति तस्य आदौ सकारस्य लोपः भवति अन्यत्र सर्वत्र यत्र झल् वर्णः अस्ति झल् वर्णः इत्युक्ते तकारः अथवा थकारः तत्रैव लोपः भवति okay so salopah kartavyah so as we saw ya s t tatra ya sutah sakarasya ubhayoh lopah skos sanyogadyorante cha iti sutrena द्विवारं सूत्रस्य प्रवृत्तिः भवति प्रथमवारं सुटः सकारः लुप्यते द्वितीयवारं यासुटः सकारः लुप्यते सो यात् यास्ताम् अत्र यासुटः सकारस्य एव लोपः झलिपरे संयोगादेः सकारस्य लोपः सो सुटः सकारः शिष्यते यास् उस् अत्र लोपः नास्ति किमर्थं संयोगः एव नास्ति अत्र so s us there is no sanyoga lopah nasti so yat yastam yasuhu rutvam visargah then yas यासुटः सकारः तस्य स्कोस् संयोगाद्योरन्ते च इत्यनेन लोपः सिप् प्रत्ययस्य सकारः शिष्यते the pratyaya sakara remains the sakara of yasut is deleted by स्कोस् संयोगाद्योरन्ते च so yas यास्तं अत्रापि यासुटः सकारस्य झलिपरे लोपः so याः यास्तं यास्त yasta so wherever you see green the green sakara is from sut the red sakara from yasut has been deleted because jhalipare the following letter after sanyoga we have takara which is jhal so yasam yasva yasma atra lopah na bhavati so neither jhal nor padanta is there so we cannot delete the sakara here yasam yasva yasma आत्मने पदे किं भवति सीय स त अत्र कुत्रापि सकारस्य लोपः न भवति nowhere because the sakara of siyut has ईकार संयोगः एव न भवति सुटः सकारस्य संयोगः भवति किन्तु तदनन्तरं स्वरः अस्ति स त अ अत्र अकारः अस्ति सर्वत्रापि स त आम् सुथ आस सुथ आम झल परकत्वं नास्ति संयोगस्य अतः आत्मनेपदे सकारलोपः न भवति किं भवति तर्हि लोपो व्योर्वलि इत्यनेन यकारस्य लोपः सो यत्र सीय स तत्र वलिपरे यकारस्य लोपः सो सीस्त सीय स्थास् सीय रन् सीय ध्वम् सीय वहि सीय महि एतेषु लोपो व्योर्वलि इत्यनेन यकारस्य लोपः भवति अन्यत्र सीयास्तां सीयास्थां सीय अत्र कोऽपि लोपः नास्ति so in the fourth step this is where we have the crucial difference between vidhiling till then it is common pratyayadeshaः यासुट् अथवा सीयुडागमः सुडागमः अत्र स्कोस् संयोगाद्योरन्ते च इत्यनेन परस्मैपदेषु सकारस्य लोपः यथासम्भवं क्रियते आत्मनेपदेषु लोपो व्योर्वलि इत्यनेन यकारस्य लोपः क्रियते so almost done after this त्रिपादी कार्याणि कर्तव्यानि अर्थात् ऋत्व विसर्गौ यासुस् इति स्थिते ससजुषोरुः खरवसानयोर् विसर्जनीयः यासुः यात् यास्तां यासुः याः पूर्वं किमासीत् यास् ससजुषोरुः खरवसानयोर् विसर्जनीयः याः यास्तं यास्त यासं यास्व यास्म आत्मनेपदे किं भवति सी स् इत्यस्ति तत्र इणः परत्वात् once we do yalopa
लोपो व्योर्वलि इत्यनेन यलोपे कृते इणः परत्वात् आदेशप्रत्यययोः इत्यनेन षत्वं भवति. So if I have to show this, so kimasti, so ta iti pratyayah, tasya siyut agamah, siy ta. Tadanantaram kim bhavati, siy s ta. Sudagamah, suttithoh. So atra linga siyut ityanena siyudagamah, siy s ta suttithoh iti sudagamah. इदानीं लोपो व्योर्वलि सीसृत लोपो व्योर्वलि इति यकारस्य लोपः. Now you have a pratyaya sakara which is preceded by a in, right? Ikara. Therefore adesha pratyayoho ityanena si sh ta आदेश प्रत्यययोः इत्यनेन षत्वं भवति. So this is 8.357. Then asya takarasya, now you have sh and ta, shtuna shtuhu, shakarat parasya takarasya shtutvam bhavati. So sishta, shtuna shtuhu ityanena shtutvam. This is 8.441. So adesha pratyayoho iti षत्वं शकारम आश्रित्य ष्टुनाष्टुः इत्यनेन ष्टुत्वं. So सीष्ट, so सीष्ट सीयास्तां, यकारः अस्ति आकारः अस्ति चेत् षत्वं ष्टुत्वं न भवति. So सीयास्तां सीरन्, सीय रन्, लोपो व्योर्वलि इति अलोपः. सीष्ठाः, so सीय स्थाः, यकारलोपे सी स थाः, सकारस्य षत्वं सीष थाः, थकारस्य ष्टुत्वे ठकारः. So सीष्ठाः, सीयास्थां सीध्वं, सीय सीवहि सीमहि. So यात् यास्तां यासुः, याः यास्तं यास्त, यासं यास्व यास्म इति परस्मैपदप्रत्ययाः. सीष्ट सीयास्तां सीरन्, सीष्ठाः सीयास्थां सीध्वं, सीय सीवहि सीमहि इति आत्मनेपदप्रत्ययाः. अनिट् प्रत्ययाः. यदि धातुः सेट् अस्ति तर्हि विधिलिङ्ग परस्मैपदे न कोऽपि भेदः. किमर्थं? तत्र सर्वः प्रत्ययः यकारादिः अस्ति. यकारादिः अस्ति चेत् किं भवति? सः वलादिः न. आर्धधातुकस्य वलादेः इत्यनेन इडागमस्य प्रसक्तिः नास्ति. सो सर्वेभ्यः धातुभ्यः प्रत्ययः समानः. परस्मैपदे प्रत्ययस्य इडागमः न भवति. आत्मनेपदे भवति. धातुः सेट् अस्ति चेत् इ सीष्ट. इदानीम् अत्र सीयुटः सकारस्यापि आदेशप्रत्यययोः इत्यनेन षत्वं भवति. इशीष्ट इशीयास्ताम् इशीरन्, इशीष्ठाः इशीयास्थाम् इशीध्वम्, इशीय इशीवहि इशीमहि इति भवति. Okay. So remember, in Ashirling Vakara, there are multiple cases where you have to apply the same sutra twice. So sometimes Skos Sanyogadyor Antecha will apply twice in the same prakriya. Sometimes Adesha Pratyayoho will apply twice in the same prakriya. So in Ishishta, so the Siyutaha Sakarasyapi Adesha Pratyayoho ityanena Shatvam Bhavati. सुटः सकारस्यापि आदेशप्रत्यययोः इत्यनेन षत्वं भवति. सो दृष्ट्वा सावधानं करणीयम्. केऽपि प्रश्नाः? I mean, both the adeshapratyayyoh will have to be applied only at the end because it is from the Yes, at the end. Yeah, before shtutva. Shtutva will come after it, but yeah. अग्रे गच्छामः. रूपाणि कथं भवन्ति इति जानीमः. So we will take the Parasmaipada and Atmanepada separately.
because there is a significant difference between Parasmaipada and Atmanepada Rupani. So Adau Parasmaipada Rupani Pashyamaha. Tatra Kanichana Vishishta Sutrani Jnatavyani. Prathamam Sutram Asti Hano Vadha Lingi. Iti Sutram. Hanadhatoho Vadha iti Adeshah Bhavati. So Ardhadhatuke iti Adhikarah Asti. Dvitiya Adhyayasya Chaturthapade. So there are several Adeshas, Dhattvadeshas, which are given specifically for Ardhadhatukas. Okay, very common. For example, Asudhatu, you have forms in Sarvadhatuka lakaras, right? So Asti, Astu, Asit, Syat. But Ardhadhatuka lakaram pashyamaha chet kim bhavati babhuva bhavishyati ityeva rupam bhavati. Kimartham iti chet tatra ardhadhatuke astehe bhuhu iti adeshah. So for all ardhadhatuka pratyayas, asudhatu does not have a form. It is replaced by bhu. Bhu dhatoho yadrupam tadeva bhavati sarveshu ardhadhatuka lakareshu. एतादृशम् अन्यदपि अस्ति यथा ब्रू धातुः अस्ति तस्य वच् इति आदेशः भवति. सो ब्रवीति ब्रवीतु अब्रवीत् ब्रूयात् इति सार्वधातुकलकारेषु भवति. किन्तु आर्धधातुकलकारं पश्यामः चेत् उवाच, कृदन्तेषु अपि उक्तवान्. ब्रवीति इत्यस्य क्तवत्वं तु उक्तवान् इत्येव. यतोहि आर्धधातुके धातोः आदेशाः विधीयन्ते. सो दट् इस् अ बिग् अधिकार. भिन्नानां धातूनाम् आदेशाः सन्ति. तत्र हन धातोः आदेशः. So this one is not for all ardhadhatukas, specifically for ling. Ardhadhatuke lingi. अर्थात आशीर्लिंग लकारे विवक्षिते आर्धधातुक अधिकारस्य विशेषः विवक्षिते विषय सप्तमी इति स्वीक्रियते. I think those of you who are attending the Kridanta course will be more familiar with this concept because Nilesh took it in quite some detail. So the thing is, when you intend to do an ardhadhatuka ling lakara, so we replace, instead of han, we replace han with vadha. Ardhadhatuke lingi han dhatoho vadha iti adeshah bhavati. Okay, so actually right at the beginning, before you do the ling lakara, we start with vadh. Even though I have expressed this, so I should probably say han dhatoreva vadha iti adeshah. Okay, so then you have vadha and yat. Yat iti pratyayah. Parasmaipadi dhatuh atah yat iti pratyayah. Tatra vadha iti adantam adantah adeshah. अतो लोपः इत्यनेन अकारस्य लोपः भवति वध्यात् इति रूपम्. So for han dhatu आशीर्लिंग लकारे रूपं भवति वध्यात्. हनो वधलिंगी इत्यनेन वध इति आदेशः भवति. वध यात् इति स्थिते अतो लोपः इत्यनेन अकारस्य लोपे वध्यात् वध्यास्तां वध्यासुः. वध्याः वध्यास्तं वध्यास्त वध्यासं वध्यास्म वध्यास्म. एकं रूपं ज्ञायते चेत् अन्यानि रूपाणि सरलानि एव. Okay. So प्रथमं सूत्रमस्ति आशीर्लिङ् लकारे हनो वध लिङि. आर्धधातुके लिङि हन धातोः वधादेशः भवति. द्वितीयं सूत्रमस्ति अकृत् सार्वधातुकयोः दीर्घः. So कृत् सार्वधातुक भिन्ने. So कृत् प्रत्ययः न सार्वधातुक प्रत्ययः न. तद् भिन्ने यकारादि प्रत्यये परे. So यत्र यकारादि प्रत्ययः कृत् न भवति सार्वधातुकम् अपि न भवति तत्र अजन्तस्य अङ्गस्य दीर्घः भवति. So if there is an ajanta anga followed by yat, आशीर्लिङ् लकारे यः यात् इति भवति सः कृत् सम्यकः अपि नास्ति
सार्वधातुकसंज्ञकः अपि नास्ति। अतः अङ्गम् अजन्तम् अस्ति चेत् तस्य दीर्घः भवति। So you have huyat, it becomes huyat. Suyat, suyat. Similarly, siyat, siyat. ह्रस्व स्वरः अस्ति चेत् तस्य दीर्घः भवति। So जियात्, जियात् गीर्वाण भारती इत्युच्यते। So जि धातुः यात् इति आशीर्लिङ्ग् लकारस्य प्रत्ययः, so it becomes जियात्। अकृत् सार्वधातुकयोर् दीर्घः इत्यनेन आशीर्लिङ्ग् लकारे अजन्तस्य अङ्गस्य दीर्घः भवति। तृतीयं सूत्रमस्ति नेरनिटि। नेः नि इति णिच् णिङ् एतयोः प्रत्यययोः सामान्येन निर्देशः। अस्माभिः इदानीं निजन्तः स्वीक्रियते। सो णिच् प्रत्ययस्य लोपः भवति। कदा भवति? अनिडादौ अर्धधातुके परे। यदि अनिट् अर्धधातुकप्रत्ययः अस्ति तर्हि णिच् प्रत्ययस्य, प्रत्ययः नाम इकारः, णिच् प्रत्यये अनुबन्धलोपे इकारः एव शिष्यते, तस्य इकारस्य लोपः भवति। So it should be अनिडादौ अर्धधातुक, अर्धधातुक प्रत्यय without an it. So then the णिच् is deleted. चोरि इति निजन्त धातुः, यात् इति प्रत्ययः। सो अत्र इट् नास्ति, वलादित्वं नास्ति इत्यतः इट् नास्ति, आर्धधातुक प्रत्ययः। नेरनिटि इत्यनेन इकारस्य लोपः। So the ikara of chori is deleted. So you get choryat, choryat. Hinti yat, ikarasya lope chintyat. Right? So त्रीणि सूत्राणि विशिष्य ज्ञातव्यानि परस्मैपदेषु। हनोवधलिङि इत्यनेन हनुधातोः वधादेशः। अकृत् सार्वधातुकयोर् दीर्घः इत्यनेन अजन्तस्य अङ्गस्य दीर्घः। नेरनिटि इत्यनेन नेः लोपः अनिडादौ अर्धधातुके परे। सो अत्र पश्यामः प्रत्ययाः समानरीत्या भवन्ति। यात् यास्तां यासुः, याः यास्तं यास्त, यासं यास्व यास्म। सो भू, भू धातोः किमपि नास्ति, भूयात्, भूयात् भूयास्तां भूयासुः, भूयाः भूयास्तं भूयास्त, भूयासं भूयास्व भूयास्म। विशेषः नास्ति। अद्यात्, अद्यात्, अद्यास्ताम् अद्यासुः, अत्रापि विशेषः नास्ति। हन् धातोः वध आदेशः। सो वध यात्, अतोलोपः इत्यनेन अकारस्य लोपे वध्यात् वध्यास्तां वध्यासुः, वध्याः वध्यास्तं वध्यास्त, वध्यासं वध्यास्व वध्यास्म। हु धातुः तृतीय गणे। So first gana is bhu and edha. Edha is atmanepadi, so we are not taking it. Ad, han, both are parasmaipadis. Third gana is hu and bhi. Hu ityatra akrit sarvadhatukayor dirghah iti dirghe huyat huyastam huyasuh. Bhi ityatra tu dirghah eva asti bhiyat bhiyastam bhiyasuh. Div yat. अत्र हलिच इत्यनेन दीर्घः भवति, because there is no guna, because yasut is kit, niti च इत्यनेन गुणनिषेधः भवति. So you have div ya, यथा दीव्यति, एवं अत्रापि यकारादौ प्रत्यये परे हलिच इत्यनेन दीर्घः भवति. So we get दीव्यात् सीव्यात्. So दीव्यात् दीव्यास्तां दीव्यासुः, सीव्यात् सीव्यास्तां सीव्यासुः, हलिच इति दीर्घः। सु सि इति पञ्चमगणे उभयत्रापि अकृत् सार्वधातुकयोर् दीर्घः इति दीर्घः। सूयात् सूयास्तां सूयासुः, सीयात् सीयास्तां सीयासुः। अग्रे
षष्ठ सप्तम अष्टम नवम किमपि नास्ति तुद् यात् तुद्यात् तुद्यात् तुद्यास्तां तुद्यासुः नुद् यात् नुद्यात् रुध् यात् रुध्यात् भिद् यात् भिद्यात् तन्यात् सन्यात् क्रियात् प्रियात् just join the dhatu with the pratyaya किमपि कार्यं न भवति सर्वत्र गुणनिषेधः स्मर्तव्यं यासुट् कित् प्रत्ययः अस्ति अतः गुणः न भवति so unless there is a special karya you just join the dhatu with the pratyaya दशमगणे चोरी यात् नेरनिटि इत्यनेन निलोपे चोर्यात् चिन्ति यात् नेरनिटि इति निलोपे चिन्त्यात् so चोर्यात् चिन्त्यात् इति रूपम् प्रश्नाः भगिनी इदानीं कित्वस्य प्रयोजनद्वयं भवति एकं तु गुणनिषेधः अपरं सम्प्रसारणम् इति किल द्वयमेव वा अथवा अन्ये अपि सन्ति वा अन्यदपि अस्ति नलोपः किं तत् किं सूत्रं तत् अनिदितां हलौपधायाः किङिति एतेषु धातुषु न दृश्यते किन्तु यथा मन्थ धातुः इत्यादि नकारः अस्ति चेत् धातौ तत्र तस्य नकारस्य लोपः भवति कितिङ् इति उभयत्रापि भवति अतः मथ्यात् इति भवति मन्थ यात् इत्यस्ति चेत् मथ्यात् इति भवति किन्तु कित्वस्य ङित्वस्य प्रयोजनं केवलं गुणनिषेधः न ङित्वे अपि गुणनिषेधः भवति नकारस्य लोपः अपि भवति so both those prayojanas are common to both ङित् and कित् अनिदितां हलौपधायाः किङिति इत्यत्र कित् अपि अस्ति ङित् अपि अस्ति ङिति च इति गुणनिषेधे अपि उभयम् अस्ति so it is only vachiswapi ajadinam kiti which applies only for kit without for ङित् okay अग्रे गच्छामः परस्मै आत्मनेपदेषु तत्रापि कानिचन सूत्राणि सन्ति किन्तु अद्य समापयामः 9:00 जातं but I want to complete this today so there is no class on Friday शुक्रवासरे वर्गः नास्ति अतः अभ्यासं कर्तुं समयः अस्ति पुनः श्रुत्वा अभ्यासं कुर्वन्तु किन्तु अद्य आशीर्लिङ् लकारं समापयामि अग्रिमसप्ताहे लिट् अथवा लुङ् उभयोः एकं स्वीकुर्मः so आत्मनेपदे कानिचन सूत्राणि यथा परस्मैपदे विशिष्टसूत्राणि ज्ञातानि हनोवधलिङि अकृत्सार्वधातुकयोर्दीर्घः हलि च आत्मनेपदे कानिचन विशिष्टसूत्राणि सन्ति तत्र प्रथमं वस्तुतः सूत्रद्वयं continuously it is there इण शीध्वं लुङ्लिटां धोङ्गात् विभाषेटः इति सूत्रद्वयम् अस्ति ध्वं प्रत्यये एव प्रयोगः both these are applicable only for the one pratyaya which is the ध्वम् मध्यमपुरुषे बहुवचने ध्वम् इति प्रत्ययः तत्र एव प्रयोगः अन्येषु प्रत्ययेषु नास्ति किमुच्यते धः धकारस्य मूर्धन्यः so there is अपदान्तस्य मूर्धन्यः इति अधिकारः अस्ति मूर्धन्यादेशः मूर्धन्यः नाम ढकारः धकारः दन्त्यः ऋटु रषाणां मूर्धा टवर्गस्य चतुर्थाक्षरः ढकारः आदेशः भवति मूर्धन्यादेशः अस्य विधीयते यत्र ध्वम् इत्यस्ति कदाचित् ढ्वम् इति भवति कदा भवति इति चेत् इण्णन्तात् अङ्गात् परस्य अङ्गम् इण्णन्तम् अस्ति चेत् सो इणः शीध्वं लुङ् लिटाम् अस्य सूत्रस्य प्रसक्तिः शीध्वं शीध्वम् इत्युक्ते आशीर्लिङ् लकारः अग्रे लुङ् लकारे लिट् लकारे उभयत्रापि अस्य सूत्रस्य प्रसक्तिः भवति अतः इदानीम् अग्रिम लकारद्वये अपि पश्यामः किमुच्यते इण्णन्तात् अङ्गात् परस्य अङ्गम् इण्णन्तं भवेत् तस्मात् परस्य शीध्वम् so शीध्वम् is dhvam preceded by siyut so शीध्वं लुङ् लिटाम् एवं लुङ् लकारे लिट् लकारे यः धकारः तस्य मूर्धन्यादेशः भवति
So for this purpose, we will take Shidhvam. Say for example, Kri dhatu asti Atmanepade. So there is Kre and Shidhvam, right? So Kre ityatra ekaraha in varnaha. So innantat angat parasya Shidhvamaha. So Kre Shidhvam iti dhakaraha bhavati. So if the anga is innanta, then in Shidhvam we convert the dhakara to dhakara. So Kre Shidhvam iti bhavati. Agrimasutreణ kimuchyate vibhasha itaha. So you have Shidhvam directly after the anga, you get dhatva compulsorily. If there is an idagama in between, if the anga is innanta and you have Shidhvam, but in between you have the idagama. So innantat angat paraha it tatah paraha Shidhvam. So if you have an innanta anga followed by it and then you have Shidhvam, tatra vikalpena murdhanyadeshah bhavati. So choray, chori iti निजंत धातुः तस्य गुणः अयादेशः. सो अयादेशे कृते चोरय यकारः इण् वर्णः. इण् स्मर्तव्यम्. इण् इति सर्वदा परणकारेण ई ऊरुल एवो ऐ औ हयवरल पर्यन्तमपि इण् अस्ति. अतः यकारः इण् वर्णः. ततः परम् इडागमः. ततः परं शीध्वम्. तत्र विकल्पेन मूर्धन्यादेशः. So you get both chorayi shidhvam and chorayi shidhvam. Ubhayam bhavati. Innantam angam tatra dhatuhu anit chet nityam murdhanyadeshah. Dhatuhu set chet vikalpena murdhanyadeshah bhavati. Sutradvayam inashidhvam lunglitam dhongat and vibhashetah. तृतीयं सूत्रम् अत्र ज्ञातव्यं. लिङ् सिचाव् आत्मनेपदेषु. आत्मनेपदेषु लिङ् लकारः सिच्. ओके, तत्र इको झल् इत्यतः झलादि इति अनुवर्तते. सो झलादिः लिङ्. झलादिः लिङ् लकारः झल् आदिः. झलादिः कदा भवति? यत्र सीयुट् अस्ति तत्र जलादिः भवति. इडागमः नास्ति इत्यर्थः. When I say जलादि, it means that it is anit. यतोहि सेट् चेत् अत्र इषीध्वम् इत्येव प्रत्ययः लिङ्लकारः. तत्र सः जलादिः नास्ति, इकारादिः अस्ति. So the लिङ्लकार, if it is anit, so anit धातोः परः लिङ्लकारः, then the dhatu, what kind of a dhatu? Igupadha. There is an ik in the upadha, after which there is a hal. Okay. Etat sutram jnatum vastutah sah kramah jnatavyah. Iko jhal halantacha lingsiccha vatmane padeshu iti sutra kramah. Tatra adau igantat parasya jhaladehe san pratyayasya kitvam vidhiyate. Anantaram halantam. So there is ik and hal, which means you have an ik in the upadha, following which there is a hal letter, following it there is a jhaladi ling. Tatra kitvam vidhiyate. So what do we mean by kitva? Niti cha iti guna nishedha bhavati. So if the dhatu is iganta kri dhatuhu, tatra sarvadhatukarddhatukayoho ityanena gunaha bhavati. Remember, the guna nishedha for parasmaipada is there because of yasut. Yasutah kitvat parasmaipade sarvada guna nishedha bhavati. Atmane pade igantasya angasya sarvadhatuka ardhadhatukayoho you can apply. You cannot apply puganta laghupadhasya cha in atmane pada. Because of this, lingsiccha atmane padeshu ityanena kitvam vidhiyate. Kitvat guna nishedha bhavati. So ashir ling lakare atmane pade sarvadhatuka ardhadhatukayoho iti gunaha bhavati.
पुगन्तलघुपधस्य च इत्यनेन गुणः न भवति. The लघुपध guna will not happen because of this kitva. It is atidesha. We call it atidesha because the property of kitva is being imposed on the ling lakara to prevent guna. So if you have tud sishta, tut sishta, kharicha iti chartvam bhavati. So sutra trayam smartavyam. So we will see the forms. So adau anit dhatun pashyamaha, anantaram set dhatun pashyamaha. So anit sishta siyastam siran, sishthaha siyastam sidhvam, siya sivahi simahi iti pratyayaha. Prathamam angam innantam asti chet. Kim bhavati? In there is guna, sarvadhatuka ardhadhatukayoho iti gunaha bhavati. इणशीध्वं लुङ्लिटां धोङ्गात् इत्यनेन मूर्धन्यादेशः अपि भवति. के धातवः चत्वारः एव सन्ति. सु becomes so, si becomes se, क्री becomes क्रे, प्री becomes प्रे. सर्वत्र सार्वधातुकार्धधातुकयोः इत्यनेन गुणः भवति. अनन्तरं इणशीध्वं लुङ्लिटां धोङ्गाद् इत्यनेन ढत्वं भवति. So सोशीष्ट सोषीयास्तां सोषीरन्, सोषीष्ठाः सोषीयास्तां सोषीढ्वम्, ढ्वम् इति ढत्वं भवति. सोषीय सोषीवहि सोषीमहि. एवं क्रेशीष्ट क्रेशीयास्तां क्रेशीरन्, क्रेशीष्ठाः क्रेशीयास्तां क्रेशीढ्वम्, क्रेशीय क्रेशीवहि क्रेशीमहि. So anit dhatuः innantam asti chet sarvadhatukarddhatukayoः iti gunaः शीध्वं लुङ्गिलिटां धोङ्गात् इति ढत्वं भवति. Innantam nasti chet, then you don't get a guna. That is the puganta laghupadhasya cha. So tud nud rudh bhid atra sarvatrapi gunaha na bhavati. लिङ्सिचावात्मनेपदेषु इति कित्वात् ङिति च इति गुणनिषेधः. The dhvam is also not converted to dhvam because the anga is not innanta. So th they are not in. So मूर्धन्यादेशः अपि न भवति, गुणः अपि न भवति. You just get kharicha. So tutsishta tutsiyastam tutsiran, tutsishtaः tutsiyastam tutsidhvam, tutsiya tutsivahi tutsimahi. Sarvam rudh also become rutsishta rutsiyastam rutsiran, bhitsishta bhitsiyastam bhitsiran, nutsishta nutsiyastam nutsiran. So dhatuh anit chet yatra innantam tatra gunaha मूर्धन्यादेशः. innantam nasti chet gunaha api na bhavati, मूर्धन्यादेशः api na bhavati. So what if it is set? Pratyayah ishishta ishiyastam ishiran, ishishtaah ishiyastam ishidhvam, ishiya ishivahi ishimahi iti pratyayah. Atra innantam angam asti chet gunaha bhavati va dhvam bhavati. Vibhashetah ityanena vikalpena मूर्धन्यादेशः. So you only have these two. Chori chinti tatra gunaha ayadeshah. Sarvadhatukarddhatukayoho echo ayavayavah. So you have choray ishishta, chorayishishta, chorayishiyastam, chorayishiran, chorayishishthah, chorayishiyastam. विकल्पेन विभाषेटः इत्यनेन चोरयिषीढ्वं चोरयिषीध्वम्, एवं चिन्तयिषीढ्वं चिन्तयिषीध्वम्. इण्णन्तम् अस्ति चेत् गुणः विकल्पेन ध्वं भवति, ढ्वं भवति. इण्णन्तं नास्ति चेत् किमपि नास्ति, केवलं ध्वं. विभाषेटः इत्यपि न भवति, गुणस्य अपि प्रसक्तिः नास्ति. सो एध तन् सन्, एधिशीष्ट एधिशीयास्ताम् एधिशीरन्, एधिशीष्ठाः एधिशीयास्ताम् एधिशीध्वम्, एधिशीय एधिशीवहि एधिशीमहि. तनिशीष्ट तनिशीयास्ताम् तनिशीरन्,
सनिशीष्ट सनिशीयास्तां सनिशीरन्. अत्र यत् रूपमस्ति ashtadhyayi.com, please note there are a couple of mistakes there in the rupas especially. So if you look at the dhatu patha, edh ityatra, so edhishidhvam ityapi diyate, kintu atra dhatvasya prasaktihi nasti. You don't get dhatva. You will also not get prakriya because this form is wrong. The anga has to be innanta, and in edh the anga is not innanta, so edhishidhvam is wrong. I will ask him, we will remove it, but if you are seeing it right now, don't be confused. You will not get dhatva there. Edhishidhvam iti ekameva rupam, anyat rupam na bhavati. So अत्र तदेव अङ्गं द्रष्टव्यं because the it is not anga before the anga. So edh इति अङ्गं तदिण्णन्तं नास्ति, अतः मूर्धन्यादेशः न भवति. So एधिशीध्वम् इति एकमेव रूपम्. So गृहकार्यम् अस्ति. So this is all परस्मैपद. You have given the rupa, you have to rewrite the prakriya. आत्मनेपदेषु प्रत्ययः दीयते, तत्र प्रक्रिया किं रूपम् इति लेखनीयम्. So you have time, please take time. So the difficulty in Ashirling Lakara is that we are not familiar. Tatra kim rupan bhavati iti na jnayate. Sarvadhatukalakareshu, even in writ and all, we know the form. So we will be able to somehow guess how to get there. Atra rupasya jnanam samanyatah na bhavati ityatah prakriyayam avadhanam datavyam abhyasam kurvantu nischayena bhavati. So the sutras, whatever are the new sutras, please understand kutra pravrittihi, skossanyogadyor antecha kutra bhavati, kutra na bhavati, etam atra मूर्धन्यादेशः कुत्र भवति कुत्र न भवति, गुणः कुत्र भवति कुत्र न भवति, तत्र विचिन्त्य अभ्यासः करणीयः. प्रयत्नं कुर्वन्तु. क्लेशः अस्ति चेत् पुनः पश्यामः. Any questions for now? येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते. धन्यवादः.